पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। नमः सर्वेभ्यः। पुनः अद्य बन्धुवाचक शब्दानां विषये पुनस्मरणं कृत्वा अग्रे गच्छामः। पुनः वयं रामायणम् अनन्तरं महाभारतं च द्वयोः इतिहासतः उदाहरणानि वयं पश्यामः। इदानीं रामायणं रामस्य कुटुम्बम्। अत्र रामः अस्ति, रामस्य पत्नी सीता, रामस्य पुत्रः कुशः, रामस्य पुत्रः लवः, सीतायाः पुत्रः कुशः, सीतायाः पुत्रः लवः। रामस्य पिता दशरथः, रामस्य माता कौसल्या, दशरथस्य पत्नी कौसल्या। इदानीं दशरथः अस्ति, दशरथस्य पुत्रः रामः, दशरथस्य पौत्रः कुशः। दशरथस्य पुत्रः रामः, दशरथस्य पौत्रः लवः। इदानीं कौसल्या, कौसल्यायाः पुत्रः रामः, कौसल्यायाः पौत्रः कुशः, कौसल्यायाः पौत्रः लवः। इदानीं सीता, सीतायाः पिता जनकः, जनकस्य पत्नी सुनयना, सीतायाः माता सुनयना, जनकस्य पुत्री सीता, जनकस्य दौहित्रः कुशः, जनकस्य दौहित्रः लवः। सुनयना, सुनयनायाः पुत्री सीता, सुनयनायाः दौहित्रः कुशः, सुनयनायाः दौहित्रः लवः। इदानीं लवः, लवस्य पिता रामः, लवस्य पितामहः दशरथः। कुशः, कुशस्य पिता रामः, कुशस्य पितामही कौसल्या। पुनः कुशः, कुशस्य माता सीता, कुशस्य मातामहः जनकः। लवस्य माता सीता, लवस्य मातामही सुनयना, लवस्य मातामहः जनकः, लवस्य मातामही सुनयना। इदानीं दशरथः, दशरथस्य
पुत्रः रामः, रामस्य पत्नी सीता, दशरथस्य स्नुषा सीता। कौसल्यायाः स्नुषा सीता। जनकस्य पुत्री सीता, सीतायाः पतिः रामः, जनकस्य जामाता रामः। सुनयना, सुनयनायाः पुत्री सीता, सीतायाः पतिः रामः, सुनयनायाः जामाता रामः। रामस्य भ्राता लक्ष्मणः, रामस्य अनुजः लक्ष्मणः, रामस्य सहोदरः लक्ष्मणः। लक्ष्मणस्य पत्नी ऊर्मिला, लक्ष्मणस्य पत्नी ऊर्मिला। सीतायाः याता ऊर्मिला, सीतायाः याता ऊर्मिला, ऊर्मिलायाः याता सीता। सीतायाः पतिः रामः, रामस्य सहोदरः लक्ष्मणः, सीतायाः देवरः लक्ष्मणः, सीतायाः देवरः लक्ष्मणः। सीता, सीतायाः पतिः रामः, रामस्य पिता दशरथः, सीतायाः श्वशुरः दशरथः, श्वशुरः। सीतायाः पतिः रामः, रामस्य माता कौसल्या, सीतायाः श्वश्रूः कौसल्या। रामः, रामस्य पत्नी सीता, सीतायाः पिता जनकः, रामस्य श्वशुरः जनकः। रामस्य पत्नी सीता, सीतायाः माता सुनयना, रामस्य श्वश्रूः सुनयना। स्पष्टम्? अस्तु, इदानीं वयम् अत्र कृष्णवंशं पश्यामः। कृष्णः, कृष्णस्य सहोदरी सुभद्रा, कृष्णस्य सहोदरी सुभद्रा, कृष्णस्य पत्नी रुक्मिणी, सुभद्रायाः पतिः अर्जुनः, अर्जुनस्य पुत्रः अभिमन्युः, सुभद्रायाः पुत्रः अभिमन्युः। इदानीम् अर्जुनः, अर्जुनस्य पत्नी सुभद्रा, सुभद्रायाः सहोदरः कृष्णः, अर्जुनस्य श्यालः कृष्णः, अर्जुनस्य श्यालः कृष्णः, अर्जुनस्य श्यालः बलरामः, अर्जुनस्य पत्नी सुभद्रा, सुभद्रायाः सहोदरः बलरामः, अतः अर्जुनस्य श्यालः बलरामः। कृष्णस्य सहोदरी सुभद्रा, सुभद्रायाः पतिः अर्जुनः, अतः कृष्णस्य आउत्तः अर्जुनः, बलरामस्य आउत्तः कृष्णः। स्पष्टम्? इदानीं धृतराष्ट्रः गान्धारी, धृतराष्ट्रस्य पत्नी गान्धारी, गान्धार्याः सहोदरः शकुनिः, धृतराष्ट्रस्य पुत्रः दुर्योधनः, दुर्योधनस्य माता गान्धारी, गान्धार्याः सहोदरः शकुनिः, अतः दुर्योधनस्य मातुलः, दुर्योधनस्य मातुलः शकुनिः।
शकुनेः सहोदरी गान्धारी, गान्धार्याः पुत्रः दुर्योधनः, शकुनेः भागिनेयः दुर्योधनः, दुर्योधनस्य सहोदरी दुच्छला, गान्धार्याः पुत्री दुश्चला। अतः शकुनेः भागिनेयी दुच्छला। भगिन्याः पुत्रः भागिनेयः, भगिन्याः पुत्री भागिनेयी। इदानीं श्रीकृष्णः, कृष्णस्य सहोदरी सुभद्रा, कृष्णस्य पत्नी रुक्मिणी, रुक्मण्याः ननान्दा सुभद्रा, रुक्मण्याः ननान्दा सुभद्रा, पत्युः सहोदरी ननान्दा। इदानीं सुभद्रा, सुभद्रायाः भ्राता कृष्णः, कृष्णस्य पत्नी रुक्मिणी, सुभद्रायाः भ्रातृजाया रुक्मिणी, सुभद्रायाः भ्रातृजाया रुक्मिणी। रावणः, रावणस्य पत्नी मन्दोदरी, रावणस्य पुत्रः मेघनादः, रावणस्य सहोदरी शूर्पणखा, मेघनादस्य पितृस्वसा शूर्पणखा, मेघनादस्य पितृस्वसा शूर्पणखा। यावत् पर्याप्तम् इति अहं चिन्तयामि। इदानीं किमपि सन्देहः अस्ति चेत् पृच्छतु। किमपि एक बन्धुपदस्य सन्देहः अस्ति चेत् पृच्छतु। इतोपि अधिक बन्धुशब्दाः सन्ति, सर्वम् अत्र अहं वदामि चेत् अधिकभ्रमणं भवति। यावत् अहम् उक्तवान्, आहुत्तः, देवरः, ननान्दा, याता, दौहित्रः, दौहित्री, पौत्रः, पौत्री, स्नुषा, श्वश्रूः, श्वशुरः, जामाता, भ्रातृजाया, पितृस्वसा, भागिनेयः, भागिनेयी, मातुलः, मातुलानि, मातुलस्य पत्नी मातुलानि। अत्र किमपि सन्देहः अस्ति चेत् कृपया पृच्छतु, नो चेत् वयम् अग्रे गच्छामः। रसः, षड् रसाः सन्ति, अथवा रुचिः, षड् रुचयः। इदानीम् अहं दर्शयामि, अत्र पश्यन्तु। गुडः, गुडः, गुडस्य रसः मधुरः, गुडस्य रसः मधुरः। गुडस्य का रुचिः? मधुररुचिः। गुडस्य का रुचिः? मधुररुचिः। अत्र लड्डुकमस्ति, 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 लड्डुकं मधुरं, लड्डुकं मधुरम् अस्ति। लड्डुकस्य रसः मधुरः, लड्डुकस्य रसः मधुरः। लड्डुकस्य रुचिः मधुररुचिः, लड्डुकस्य रुचिः मधुररुचिः। चाकलेयः, चाकलेयः मधुरः, चाकलेयः मधुरः। शर्करा मधुरा, लड्डुकं मधुरं, लड्डुकं मधुरं,
शर्करा मधुरा चाकलेहः मधुरः चाकलेहः मधुरः मरीचिका रक्तमरीचिका मरीचिकायाः रसः कटुः मरीचिकायाः रुचिः कटुरुचिः मरीचिकायाः रसः कटुः अनन्तरं हरितमरीचिका हरितमरीचिकायाः रसः कटुः अत्र गृहे पत्नी क्वथितं करोति कदाचित् क्वथितं कटुः भवति क्वथितं कटुः भवति कटुः मरीचिका कटुः अनन्तरं सारः कदाचित् कटुः भवति सर्वदा कटुः न कटुः क्वथितं कटुः भवति कटुः मधुरं कटुः मरीचिकायाः रसः कटुः अस्तु अनन्तरं दृश्यते वा तिन्त्रिणी तिन्त्रिणी तिन्त्रिण्याः रसः अम्लः तिन्त्रिण्याः रसः अम्लः जम्बीरफलं जम्बीरफलस्य रसः अम्लः जम्बीरफलस्य रसः अम्लः दधि कदाचित् अम्लं भवति दधि कदाचित् अम्लं भवति अम्लः कारवेल्लं कारवेल्लं कारवेल्लस्य रसः तिक्तः कारवेल्लस्य रुचिः तिक्तरुचिः तिक्तरुचिः कारवेल्लस्य रसः तिक्तः निम्बूपत्रं निम्बूपत्रस्य रुचिः तिक्तः अतः कारवेल्लं बालकाः न इच्छन्ति कारणं तिक्तरसः कारवेल्लस्य रसः कः कारवेल्लस्य रसः तिक्तः अनन्तरं शर्करायाः रसः कः शर्करायाः रसः मधुरः शर्करायाः रसः मधुरः मरीचिका मरीचिकायाः रसः कः मरीचिकायाः रसः कटुः कटुः जम्बीरफलं जम्बीरफलस्य रसः कः जम्बीरफलस्य रसः अम्लः कदाचित् आम्रफलस्य रसः अम्लः भवति कदाचित् आम्रफलस्य रसः मधुरः भवति रसः कः अन्य एकः रसः अस्ति इदानीं पूगीफलं प्रदर्शयामि भवन्तः द्रष्टुं शक्नुवन्ति वा इति पश्यन्तु यदा ताम्बूलं भवति ताम्बूले ताम्बूलम् अत्र एतत् सर्वं स्थापयामः अनन्तरम् एतत् पूगीफलं स्थापयित्वा वयं खादामः किल एतदेव पूगीफलं पूगीफलस्य रसः कषायः पूगीफलस्य रसः कषायः आमलकम् आमलकस्य रसः कषायः पूगीफलस्य रसः तुवरः कषायः अपि अस्ति तुवरः अपि संस्कृतपदमेव तुवरः तमिळ् भाषायां तदेव तुवर्पु इति आगतं तुवरः अन्य किमपि एक आयुर्वेद कषायः भवति आयुर्वेद कषायस्य
रसः कषायः। अतः इदानीं वयं पठितवन्तः षड् रसाः सन्ति। षड् रसाः मधुरः, कटुः, अनन्तरम् अम्लः, तिक्तः, कषायः। अन्येक एक मुख्यरसः अस्ति लवणः। लवणः लवणं लवणं लवणस्य रसः लवणः। समुद्रजलस्य रसः लवणः। कदाचित् गृहे कूपः अस्ति, कूपस्य जलस्य अपि रसः लवणः भवति चेत् कष्टं भवति। अतः इदानीं षड् रसाः सन्ति। मधुरः, अनन्तरं कटुः, लवणः, तिक्तः, अम्लः, कषायः। कषायः अथवा तुवरः, त्वरः न तुवरः, कषायः तुवरः। इदानीं भवन्तः किमपि किमपि वाक्यं वदति वा? चाकलेहस्य रसः मधुरः। तादृशं किमपि एकवाक्यं मुखात् भवतु। यत् अहम् उक्तवान् तदेव पुनः अपि वक्तुं शक्नोति, अथवा नूतनतया किमपि कल्पनामपि करोतु। एकैक वदतु। हेमाली भगिनी एकां पृच्छतु कोऽपि सामान्यविषये वदतु। अत्र मिष्टान्नं भवति गृहे। कदलीफलस्य रसः मधुरः। कदलीफलस्य उत्तमं, कदलीफलस्य रसः मधुरः। तादृशं वदतु। इदानीं बहु सुलभमेव, अस्माकं परिचयः एव अस्ति। वाळपू किं वदामि? वाळपू वाळपू कदली पुष्पं। कदलीपुष्पस्य रसः कषायः। उत्तमं, कदलीपुष्पस्य रसः कषायः। बहु अति उत्तमम्। आमलकफलस्य रसः कषायः एव। अम्लः अम्लः न न न। अन्ये वदतु तिन्त्रिणी, तिन्त्रिण्याः रसः अम्लः। कदाचित् आम्रफलस्य रसः अम्लः भवति, आमलकस्य रसः कषायः अथवा तुवरः। वदतु। निम्बूफलस्य रसः अम्लः। निम्बूफलस्य रसः मधुरः। भवती निम्बूफलं खादतु। निम्बूफलस्य रसः मधुरः। निम्बूपर्णस्य रसः तिक्तः। निम्बूपर्णस्य रसः तिक्तः। कारवेल्लस्य रसः तिक्तः। गुडस्य रसः मधुरः। गुडस्य उत्तमम्। पायसस्य रसः मधुरः। उत्तमं, पायसस्य रसः मधुरः। उत्तमं। तादृशं मधुरः। मधुवर्गस्य रसः हनी। तत्र मधुनः रसः मधुरः। मधुनः रसः मधुरः। मोदकस्य रसः मधुरः। मोदकस्य रसः मधुरः। कदाचित् मोदकस्य रसः कटुः अपि भवति। कटुमोदकानि अपि वयं निर्माणं कुर्मः। कदाचित् लवणमपि भवति। मोदकस्य रुचिः लवणः अपि भवति। अधिकं लवणं स्थापयति चेत् द्विवारं लवणं स्थापयतु, मोदकस्य रुचिः अथवा मोदकस्य रसः लवणः भवति। गणेशपूजा समये मोदकस्य रसः मधुरः। उत्तमम्। अस्तु, इदानीं वयम् अग्रे गच्छामः वा? इदानीं शरीर
अवयवानां विषये किञ्चित् वयं पश्यामः। अस्तु न दृश्यते दृश्यते। महोदय। उत्तमम् उत्तमम्। इदानीम् उपरि शिरः, अत्र चित्रं पश्यतु, शिरः अथवा तस्य अन्य नाम मस्तकं। शिरः अथवा मस्तकं। शिरः केशः, केशः केशाः। केशस्य वर्णः कृष्णः बालकस्य, मम तो केशस्य वर्णः श्वेतः। केशः केशः शिरः। अनन्तरं ललाटः अथवा ललाटं, द्वयमपि शुद्धं। ललाटम् अथवा ललाटः। ललाटे महिलाः तिलकं धारयन्ति। ललाटः कुङ्कुमं, कुङ्कुमं धरन्ति महिलाः ललाटे। अस्तु। अनन्तरं नेत्रं, नेत्रद्वयम् अस्ति, नेत्रम्। अनन्तरं कर्णः, कर्णद्वयम् अस्ति, कर्णः। अनन्तरम् इदानीम् अत्र किञ्चित् आगच्छामि। शिरः अथवा मस्तकं, ललाटः, ललाटं। मम ललाटे विभूतिः अस्ति, ललाटः। केशः, मम केशाः श्वेताः, केशः। कर्णः, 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 कर्णः। अनन्तरं नेत्रं, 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 नेत्रम्। उपनेत्रं, नेत्रं, नेत्रम्, एतत् उपनेत्रं, नेत्रं। नासिका, मम नासिका, नासिका। कपोलः, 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 कपोलः। चिबुकं, चिबुकं, चिबुकं। पूर्णं हनुः, हनुमान्, हनुः, हनुः, हनुमान्, हनुः। ग्रीवा, ग्रीवा, ग्रीवा। सुग्रीवः, सुष्ठुग्रीवा इति सुग्रीवः, ग्रीवा, ग्रीवा। कण्ठः, नीलकण्ठः, कण्ठः। स्कन्दः, स्कन्दः, स्कन्दः। भुजः, भुजः। हस्तः, हस्तः। अंगुली, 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 अंगुल्यः, अंगुली, अंगुली। पुनः एकवारं वदामि। शिरः, मस्तकं, ललाटः, कर्णः, कर्णः, नासिका, नासिका। मुखं, पूर्णं मुखं, मुखं, पूर्णं मुखं, मुखम्। एकः शब्दः मुखं, मुखं। जिह्वा, मुखे अस्ति जिह्वा, जिह्वा। दन्ताः, दन्ताः, दन्ताः। ओष्ठः, ओष्ठः, ओष्ठौ। महिलाः ओष्ठौ रक्तवर्णं स्थापयन्ति, ओष्ठौ। ओष्ठः, ओष्ठः, ओष्ठौ। कपोलः, कपोलः। चिबुकं, चिबुकं। ग्रीवा, ग्रीवा। कण्ठः, स्कन्दः, भुजः, हस्तः, अंगुली, अंगुल्यः, अंगुली, अंगुल्यः। वक्षस्थलं, वक्षस्थलं। उदरं, वक्षस्थलं, उदरम्। ऊरुः, ऊरुः। वक्षस्थलं, उदरम्,
ऊरुः अतः ऊरुकं धरति बालकः इदानीम् ऊरुकं धरति अर्धोरुकं धरति यदा कार्यालयं गच्छति तदा ज्येष्ठाः ऊरुकं धरन्ति अत्र एषः बालकः अर्ध ऊरुकम् इदानीं धरति अनन्तरं जानु अनन्तरं पादः यावत् पर्याप्तं पादः इतोपि अधिकाः सन्ति तद् अनन्तरं वयं पश्यामः एकस्मिन् दिने सर्वं न भवितुम् अर्हति इदानीम् एतद् अहं निष्कासयामि भवन्तः किमपि वदति वा एतस्मिन् विषये वदतु मम केशः कृष्णः केवलम् एकः केशः अस्ति वा केशाः केशाः मम केशाः कृष्णाः अथवा कृष्णवर्णीयाः मम कपोले न्यच्चम् अस्ति ओहो एवं वा लक्ष्यमस्ति वा मम कपोलः मम नासिकाभरणम् अस्ति मम नासिकायां नासिकाभरणम् अस्ति उत्तमम् अनन्तरं शिवस्य कण्ठः नीलः शिवस्य कण्ठः नीलः अतः नीलकण्ठः उत्तमम् इदानीं पश्यतु संस्कृतम् आगतम् गणेशस्य उदरं बृहत् अस्ति इदानीं पश्यतु मुखे संस्कृतम् अस्ति भवन्तः किञ्चित् अभ्यासं करोति चेत् षण्मासाभ्यन्तरे सरलतया सुखेन संस्थेन सम्भाषणं भवन्तः सर्वे कुर्वन्ति शिवस्य ललाटे नेत्रम् अस्ति शिवस्य ललाटे एकनेत्रम् अस्ति शिवस्य नेत्रत्रयम् अस्ति शिवस्य ललाटे एकं नेत्रम् अस्ति उत्तमं वाक्यं शिवस्य शिरसि गंगा अस्ति अथवा गंगा माता अस्ति भीमस्य भुजः विशालः उत्तमम् महिलाः सर्वे कण्ठे स्वर्णमाला धरन्ति अत्र जिह्वा पत्रमपि पश्यतु जिह्वा दन्तः चिबुकं कण्ठः पादः करतलं स्कन्दः अङ्गुली नखः अन्य सर्वं न आवश्यकम् इदानीम् अस्तु इदानीं प्राणिनां नामानि अत्र केवलम् अत्र नामपरिचयः एव वोकबुलरी वर्धनमेव तावदेव अधिक चित्रं दृष्ट्वा वयम् अवगन्तुं शक्नुमः अहम् उच्चारणं करोमि सिंहः अत्र चित्रं दृश्यते वा सम्यक् दृश्यते महोदय दृश्यते अत्र प्रथमः अस्ति अत्र सिंहः अत्र एव सिंहः अस्ति अनन्तरं व्याघ्रः सिंहः व्याघ्रः बल्लूकः अहम् उपरि एव आगच्छामि इदानीं बल्लूकः पार्श्वे वानरः अस्ति वानरः अधः शृगालः गजः हरिणः अनन्तरं वृकः हरिणः वृकः पुनः एकवारं वदामि सिंहः व्याघ्रः बल्लूकः वानरः शृगालः गजः हरिणः वृकः वराहः ऋषभः महिषः उष्ट्रः अजः धेनुः अश्वः बिडालः म्याव् म्याव् बिडालः मेषः गर्दभः शुनकः शुनकः तस्य अन्य नाम कुक्कुरः वदतु शुनकः वदतु कुक्कुरः शुनकः
पुनः अहम् एकवारं वदामि वराह अवतारं वयं जानीमः वराह अत्र चित्रं दृष्ट्वा वयं वदामः वराहः वृषभः महिषः अनन्तरम् उष्ट्रः राजस्थान मध्ये उष्ट्रः भवति अत्र तञ्जावूर् मध्ये उष्ट्रः न भवति अजः धेनुः अश्वः बिडालः म्याव् म्याव् बिडालः मेषः मेषः अपि हिमालय अत्र शिम्ला मध्ये मेषाः भवन्ति मेषः गर्दभः शुनकः कुक्कुरः शुनकः कुक्कुरः अस्तु मार्गे अश्वः धावति अथवा मम गृहे कुक्कुरः अस्ति मम ग्रामे धेनुः अस्ति धेनुः क्षीरं ददाति ऋषभः कृषिक्षेत्रे कार्यं करोति ऋषभः अनन्तरं ईश्वरस्य वाहनं ऋषभः तादृशं वदतु वने सिंहः अस्ति वने सिंहः अस्ति राजस्थान नगरे उष्ट्रः अस्ति राजस्थान प्रदेशे उष्ट्रः अस्ति राजस्थान नगरं न राजस्थान एक प्रदेशः मम गृहे एक शुनकः अस्ति मम गृहे शुनकः अस्ति मार्गे शुनकः इतस्ततः धावति ईश्वरस्य वाहनं ऋषभः ऋषभः क्षीरं न ददाति धेनुः एव ददाति स्पष्टम् अत्र कृषिक्षेत्रे ऋषभः कृषिकार्यं करोति ऋषभद्वयं कृषिकार्यं करोति कर्षणं करोति धेनुः न करोति धेनुः क्षीरं ददाति इदानीं मार्गे अश्वः धावति अश्वः तृणानि खादति अश्वः वेगेन गच्छति तादृशम् उक्त्वा अग्रे वयं गच्छामः अश्वः वेगेन गच्छति उत्तमं तादृशं वदतु वृक्षे वानरः धावति वृक्षे वानराः सन्ति वृक्षतः वानरः कूर्दति अथवा एकवृक्षतः अन्यवृक्षं वानरः कूर्दति स्पष्टं वा इदानीं मम उदरं रिक्तम् अस्ति इदानीं भोजनकालः अभवत् अतः मम उदरं रिक्तम् अस्ति मध्याह्ने अहं विशेषभोजनं खादितवान् तदनन्तरं मम उदरं पूर्णम् अभवत् पूर्णम् इदानीम् अत्र चषकः अस्ति इदानीं चषकः रिक्तः अस्ति किमपि नास्ति चषकः रिक्तः अस्ति पूर्वं चषके जलम् आसीत् पूर्णं जलम् आसीत् अहं पीतवान् पूर्णं जलम् आसीत् इदानीं चषकः रिक्तः किमपि नास्ति अनन्तरम् अत्र पेटिका अस्ति इदानीं पेटिका अपि रिक्ता अस्ति पूर्वं पेटिका पूर्णा आसीत् पेटिका इदानीं रिक्ता अस्ति पूर्वं पेटिका पूर्णा आसीत् इदानीं जलकूप्यां जलम् अस्ति जलकूपी इदानीं पूर्णा अस्ति जलमस्ति अन्य जलकूपी रिक्ता अस्ति जलं नास्ति जलकूपी रिक्ता अस्ति नदी अस्ति इदानीं नद्यां जलं पूर्णमस्ति ग्रीष्मकाले नदी रिक्ता अस्ति इदानीं वृष्टिकाले नद्यां जलं पूर्णमस्ति घटः अस्ति घटः इदानीं रिक्तः अस्ति किमपि नास्ति
घटः इदानीं रिक्तः अस्ति प्रातःकाले दधि पूर्णमासीत् प्रातःकाले इदानीं रिक्तमस्ति स्थालिका इदानीं रिक्ता अस्ति पूर्वम् अन्नं पूर्णमासीत् अन्नं पूर्वं कल्पनां करोतु पूर्वम् अन्नं पूर्णमासीत् इदानीं रिक्ता अस्ति रिक्तः घटः रिक्तः अस्ति स्थालिका रिक्ता अस्ति इदानीं कोरोना कारणात् विद्यालयः रिक्तः अस्ति छात्राः न सन्ति अध्यापकाः न सन्ति अध्यापिकाः न सन्ति इदानीं विद्यालयः रिक्तः अस्ति गतवर्षे विद्यालयः पूर्णः आसीत् यदा उत्सवः भवति तदा मन्दिरं पूर्णं भवति सर्वत्र जनाः मन्दिरं पूर्णं भवति इदानीं कोरोना समये मन्दिरं रिक्तं भवति रिक्तः रिक्ता रिक्तं पेटिका रिक्ता अस्ति अनन्तरं चषकः रिक्तः अस्ति कंसः इदानीं किमपि नास्ति कंसः रिक्तः अस्ति पूर्वं कंसे क्षीरम् आसीत् पूर्णम् आसीत् क्षीरम् अहं पीतवान् इदानीं कंसः रिक्तः अस्ति नदी पूर्वं रिक्ता आसीत् इदानीं पूर्णा अस्ति पूर्णं रिक्तं पूर्णा रिक्ता पूर्णः रिक्तः इदानीम् अत्र लोकयानम् अस्ति लोकयानम् इदानीं रिक्तमस्ति लोकयानम् इदानीं कोरोना कारणात् जनाः लोकयाने न गच्छन्ति लोकयानं रिक्तमस्ति पूर्वकाले तु पूर्णम् आसीत् लोकयानं पूर्णम् आसीत् अतः किमपि वदन्ति वा भवन्तः पूर्वं स्यूते धनं पूर्णमासीत् इदानीं पश्य कण्डोलः पूर्णः कण्डोलः रिक्तः कण्डोलः वयं जानीमः अहं दर्शितवान् पूर्वमपि कण्डोलः अत्र चित्रे अस्ति कण्डोलः पूर्णः कण्डोलः रिक्तः कण्डोलः पूर्णः चषकः रिक्तः चषकः पूर्णा स्थालिका उपरि अत्र फलानि सन्ति पूर्णा स्थालिका रिक्ता स्थालिका किमपि नास्ति स्थालिकायाम् इदानीम् अत्र वर्गप्रकोष्ठः रिक्तः अस्ति पूर्वं वर्गप्रकोष्ठः पूर्णः आसीत् इदानीम् अत्र रिक्तः अस्ति वर्गप्रकोष्ठः लोकयानं पूर्णमस्ति प्रथमलोकयानं तत्र लोकयानं पूर्णमस्ति अन्यलोकयानम् अत्र लोकयानं रिक्तमस्ति भवन्तः इदानीं किमपि वदन्तु वाक्यानि कल्पनां करोतु वदतु तावदेव कोरोना काले नाटकशालाः रिक्तः अस्ति पूर्वं पूर्णम् आसीत् पूर्णमासीत् किं सभा पूर्णा आसीत् ओके नाटकसभा इदानीं रिक्ता अस्ति पूर्वं पूर्णा आसीत् नाटकसभा ओके वदतु ईदृशं किमपि वदतु इदानीं गृहस्य कूपः अस्ति कूपे जलं पूर्णम् अस्ति पूर्वं कूपः
रिक्तः आसीत् अथवा किञ्चित् जलम् आसीत्। इदानीं कूपः पूर्णः अस्ति, जलपूर्णः अस्ति कूपः। अनन्तरं कलशः जलपूर्णः अस्ति, कलशः। घटः जलपूर्णः अस्ति। इदानीं तडागः जलपूर्णः अस्ति, तडागः। उदरं पूर्णम् अस्ति। इदानीं तु पूर्णं न भवति, तदनन्तरं एकघण्टा अनन्तरम् उदरं पूर्णं भवति। नो चेत् अग्रे गच्छामः वा? भवन्तः मुखम् उद्घाटयन्तु, कानिचन वाक्यानि वदतु, किमपि कल्पनां करोतु। पात्रं पूर्णम् अस्ति, पात्रं रिक्तम् अस्ति, पात्रे पूर्णं शर्करा आसीत्, इदानीं रिक्तम् अस्ति, शर्करा नास्ति, तादृशं किमपि। स्थालिकायां लड्डुकानि आसन्, स्थालिका पूर्णा आसीत्। स्यूतः पूर्वं पूर्णः आसीत्, फलानि आसन्, वस्तूनि आसन्। स्यूतः पूर्वं पूर्णः आसीत्, इदानीं रिक्तः अस्ति, सर्वं निष्कासितं। कण्डोले फलानि आसन्, कण्डोलः पूर्णः आसीत्। केन कारणेन? फलानि आसन्, अतः कण्डोलः पूर्णः आसीत्। इदानीं भवती सर्वफलानि खादितवती, इदानीम् अत्र कण्डोले एकफलमपि नास्ति, अतः इदानीं कण्डोलः रिक्तः अस्ति। कारणं किं? भवती सर्वाणि फलानि भवती एव खादितवती। अतः एव उदरवेदना। पश्यतु, कति वाक्यानि, कल्पनां करोतु, ईदृशं वदतु। पूर्वं चषकः पूर्णः आसीत्, इदानीं चषकः रिक्तः अस्ति। इदानीं वयं जानीमः कति वर्गे कति छात्राः पठन्ति, कति पाण्डवाः सन्ति, कति कौरवाः सन्ति, हस्ते कति अङ्गुल्यः सन्ति, रावणस्य कति मुखानि सन्ति, कति। यत्र उत्तरं कण्डोले कति आम्रफलानि सन्ति? 1 2 3 4 5। कण्डोले 5 आम्रफलानि सन्ति। यत्र गणनां कृत्वा उत्तरं संख्या रीत्या वक्तुं शक्नुमः, तत्र कति इति प्रश्नः भवति। कति संख्यात्मकः भवितुमर्हति, किन्तु साध्यं। कति वृक्षाः सन्ति, किन्तु गणनां कर्तुं शक्नोति। अत्र 100 वृक्षाः सन्ति, 1000 वृक्षाः सन्ति, 1,00,000 वृक्षाः सन्ति। अत्र योग्यः, गणना योग्यः विषयः एव। यत्र गणना शक्यते, कति महिलाः अत्र मन्दिरे सन्ति, लक्षाधिकं भवति चेदपि वयं 1 2 3 इति गणनां कर्तुं शक्नुमः इति भवति चेत् तत्र कति इति प्रयोगः भवति। कुत्रचित् तादृशम् 1 2 3 इति वयं गणनां कर्तुं न शक्नुमः। उदाहरणार्थं, कूप्यां जलम् अस्ति, कूप्यां कियत् जलम् अस्ति? कूप्यां किञ्चित् जलम् अस्ति, कूप्यां पूर्णं जलम् अस्ति, कूप्यां कियत् जलम् अस्ति, कियत्। अत्र किमपि गणना वक्तुं 1 2 3 इति वक्तुं न शक्नुमः। अतः कूप्यां बहु धनम् अस्ति, बहु जलम् अस्ति। इदानीं तडागः अस्ति, तडागे कति जलम् अस्ति इति प्रष्टुं शक्नुमः वा? 1 2 3 इति गणना भवति वा? न भवति। तडागे कियत् जलम् अस्ति? तडागे इदानीं किञ्चित् जलम् अस्ति, तडागे इदानीम् अधिकजलम् अस्ति, तडागे इदानीं पूर्णजलम् अस्ति, पूर्णं जलम् अस्ति। अतः तत्र यत्र संख्यात्मक उत्तरं न भवति, तत्र कियत् इति प्रयोगः भवति। कियत् धनम् अस्ति? कियत् धनम् अस्ति? अरे, वित्तकोशे तु बहु धनम् अस्ति। अनन्तरं मम मित्रस्य गृहे बहु धनम् अस्ति, मम गृहे किञ्चित् धनम् अस्ति। कियत् धनम् अस्ति? किञ्चित्। मम कोशे किञ्चित् धनम् अस्ति, अधिकधनं नास्ति। एकः धनिकः भवति चेत् तस्य तु गृहे बहु धनम् अस्ति, तस्य कोशे बहु धनम् अस्ति। कियत् धनम् अस्ति? अनन्तरं कियत्, किमपि तादृशं, कियत् तैलम् अस्ति,
कियत् ईदृशं किमपि एकं वाक्यं वदति वा कियत् उपयुज्य अथवा कति उपयुज्य कति अनन्तरं कियत् अपि वदतु यत्र संख्या भवितुं न उत्तरं संख्यात्मकः न भवति तावदेव इदानीं भवती पृच्छति चेत् अत्र एकं पात्रम् अस्ति पात्रे कियत् क्षीरम् अस्ति इति वयं पृच्छामः चेत् तदेव शुद्धं पात्रे कियत् क्षीरम् अस्ति सः विक्रेता किं वदति पात्रे 10 लीटर् क्षीरम् अस्ति इति वदति पात्रे 10 लीटर् क्षीरम् अस्ति इति वदति तेन कारणेन पात्रे कति क्षीराणि सन्ति इति प्रश्नः न भवति प्रश्नं पात्रे कियत् क्षीरम् अस्ति अत्र उत्तरं पात्रे अधिक क्षीरम् अस्ति किञ्चित् क्षीरम् अस्ति अथवा पात्रे 5 लीटर् क्षीरम् अस्ति तत् सर्वं भवितुम् अर्हति किन्तु अत्र एव अत्र किमपि गणना भवति वा पात्रे कन्दुकानि भवति 1 2 3 इति वयं गणनां कर्तुं शक्नुमः पात्रे कदलीफलानि पुनः वयं कति कदलीफलानि सन्ति 1 2 3 इति वयं गणनां कर्तुं शक्नुमः पात्रे पायसम् अस्ति चेत् 1 2 3 इति पायसस्य गणना भवति वा न भवति पात्रे कियत् पायसम् अस्ति इति प्रश्नः माता वदति पात्रे 1 लीटर् पायसम् अस्ति तादृश उत्तरं भवितुमर्हति किन्तु अत्र 1 लीटर् इति उत्तरम् आगतम् इति कारणात् कति न भवति कारणं यदा कति पायसम् अस्ति इति वदामः चेत् 1 2 3 इति पायसस्य गणना भवितुम् अर्हति वा पायसस्य तादृश गणना भवितुं न अर्हति केवलं पायसस्य परिणामः किम् इत्येव वक्तुं शक्नुमः अतः अत्र कियत् एव प्रयोगः भवति किन्तु पात्रे कति फलानि सन्ति इत्युक्ते अत्र एकैकफलं 1 2 3 4 5 इति गणना भवति अतः तत्र कति इति प्रयोगः क्षीरं भवतु पायसं भवतु तत्र कति इति प्रयोगः कर्तुं न शक्नुमः केन कारणेन 1 2 3 इति गणना न भवति किन्तु तस्य परिमितविषये उत्तरं संख्यात्मकं भवितुम् अर्हति पात्रे कियत् क्षीरम् अस्ति पात्रे इदानीमेव मम पत्नी क्षीरम् आनीतवती लीटर् 2 इति चिन्तयतु अहं पृच्छामि पात्रे कियत् क्षीरम् अस्ति सा वदति लीटर् 2 क्षीरम् अस्ति शुद्धमेव किन्तु तत्र प्रयोगः प्रश्नः कियत् एव भवति इदानीम् अवगतं कति कियत् अत्र अस्माकं सम्भाषणसमये एतस्य आवश्यकता अस्ति भवन्तः इदानीं वदन्तु तालिकायां कियत् भोजनम् अस्ति कियत् भोजनम् अस्ति बहु भोजनम् अस्ति किञ्चित् भोजनम् अस्ति स्वल्प भोजनम् अस्ति स्वल्प इति अपि वक्तुं शक्नुमः स्वल्प भोजनम् अस्ति अस्तु तादृशं शीघ्रं शीघ्रं वदतु अधिकसमयः नास्ति कूप्यां कियत् फलरसम् अस्ति कूप्यां कियत् फलरसः अस्ति कूप्यां कियत् फलरसः अस्ति खण्डोले कति बिल्वपत्राणि सन्ति एक पूर्णदिनम् उपविश्य गणनां करोतु तत् गणना योग्यः भवत्याः समयः अस्ति वा न वा भिन्नविषयः किन्तु गणना योग्यः भवति चेत् तत्र कति एव कति नक्षत्राणि सन्ति भवती तु गणनां कर्तुमेव न शक्नोति किन्तु एकः देवः ईश्वरः आगच्छति गणनां कर्तुं शक्नोति अतः तत्र कति नक्षत्राणि सन्ति अत्र समुद्रे कियत् लवणम् अस्ति तत्र कियत् एव कति लवणम् अस्ति 1 2 3 इति वक्तुं शक्नोति वा समुद्रे कियत् लवणम् अस्ति समुद्रजले कियत् लवणम् अस्ति कियत् जलम् अस्ति द्रोण्यां कियत् जलम् अस्ति उत्तमं पात्रे कियत् पायसम् अस्ति उत्तमं सर्वदा बालकः पृच्छति एव पात्रे पायसम् अस्ति कियत् पायसम् अस्ति इति बालकः पृच्छति किञ्चिदेव रेशन् करोति चेत् तस्य दुःखं भवति अस्तु इदानीं कथां शृण्मः वा कथायाः समयः आगतः भवन्तः सर्वे म्यूट् मध्ये गच्छन्तु अस्तु महाभारततः एका कथा अत्र
पाण्डवानाम् अज्ञातवासकालः अत्र पाण्डवाः सन्ति, द्रौपदी अपि अस्ति। यदा अज्ञातवासकाले बदरिकाश्रमः ते गच्छन्ति। बदरिकाश्रम अत्र वातावरणं बहु सम्यक् अस्ति, रमणीयं वातावरणं। ते सर्वे विहरन्ति, सन्तोषम् अनुभवन्ति, सर्वं भवति। एकस्मिन् दिने एकं पुष्पम् अत्र वायुना आनीतं, पुष्पम् आनीतं। द्रौपदी तं पुष्पं स्वीकृतवती। अत्यन्त सुगन्धः, सुगन्धं पुष्पम् अधिकसुगन्धः बहिः आगच्छति। अनन्तरम् अतिसुन्दरं पुष्पं। समीपे भीमः आसीत्। द्रौपदी भीमम् उक्तवती, अहम् एतत् पुष्पं बहु इच्छामि, कृपया भवान् गच्छतु, बहूनि पुष्पाणि, ईदृशानि पुष्पाणि आनयतु, केवलम् एकपुष्पं न पर्याप्तम् इति सा उक्तवती। अस्तु, पत्नी वदति चेत् पतिः किं करोति? अहं करोमि, अस्तु एव वदति। अस्तु इति उक्त्वा सः गच्छति। कुतः आगतः? एकः सुगन्धः अस्ति किल, सुगन्धम् आस्वाद्य सः मार्गे गच्छति। किञ्चित् दूरे एकः पर्वतः अस्ति, सौगन्धिक पुष्पं, तस्य एक वनमस्ति, गन्धमादन पर्वतः इति। पर्वतः, वनमपि अस्ति, समीपे एकः पर्वतः अस्ति, गन्धमादन पर्वतः। तत्र सः गतवान्। अत्र एक द्वारमस्ति, गुहा द्वारमस्ति, अन्तः गन्तव्यम्। अन्तः गच्छति चेत् सुगन्धः तत्र नयति। तत्र गच्छति चेत् पुष्पाणि मिलन्ति, अत्र वाटिका अस्ति इति एतस्य चिन्तनं भीमस्य। यदा सः तत्र गच्छति, तस्य गन्धमादन पर्वतः तस्य नाम। अत्र गुहायाः पुरतः एकः वानरः सामान्य रूपं धृत्वा अत्र शयनं करोति। ज्येष्ठः वानरः, बृहत् आकारः नास्ति, सामान्य आकारः, किन्तु सः वास्तविकम् आञ्जनेयः। द्वापरयुगे अपि आञ्जनेयः आगतवान्। भीमः यदा द्वारस्य पुरतः आञ्जनेयः निद्रां करोति। एषः भीमः अन्तः गन्तव्यं, किन्तु यदा किमपि वानरः भवतु, मृगः भवतु, मनुष्यः भवतु, लङ्घ्य कूर्दनं कृत्वा गमनम् उत्तमं नास्ति। केन कारणेन एकैकस्य शरीरे ईश्वरः अस्ति। जन्तुः भवतु, मनुष्यः भवतु, शरीरे ईश्वरः अस्ति। अतः अस्माकं संस्कृतिः तादृशं नास्ति। अतः सः उत्तिष्ठतु इति शब्दैः उत्थापितवान्। कः? भीमः। तदा आञ्जनेयः, एषः न जानाति एषः आञ्जनेयः इति, वानरः इत्येव चिन्तयति। नेत्रद्वयम् उन्मील्य सः पृच्छति, अरे भो, अहं निद्रायाम् अस्मि, किमर्थं मां पीडयति? अहं निद्रां करोमि, भवान् गच्छतु इति वदति। तदा एषः वदति, मया तत्र गन्तव्यं, भवान् अन्यत्र गच्छतु, मम मार्गं ददातु इति वदति।
वानरः वदति उपरि कूर्दनं कृत्वा गच्छतु। भीमः वदति न, अहं कूर्दनं न करोमि, केन कारणेन अत्र अस्माकं संस्कृतिः तादृशं नास्ति, अहं कूर्दनं न करोमि। पुनः भवान् आञ्जनेयवत् दृश्यते। वानरः, भवान् आञ्जनेय एव एकः वानरः, अहं तु आञ्जनेयभक्तः, अहं कथम् एतत् वानरस्य कूर्दनं कृत्वा गच्छामि, न लङ्घनं कृत्वा न गच्छामि। अतः भवान् इतः गच्छतु, मम मार्गं ददातु इति वदति। तदा आञ्जनेयः वदति, पश्यतु अहं बहु ज्येष्ठः, मम इदानीं शक्तिः नास्ति, अतः भवान् कथञ्चित् गच्छतु, मां न पीडयतु इति वदति। तदा भीमः वदति अस्तु, किन्तु भवतः एतदस्ति पुच्छः अस्ति, तद् भवान् किञ्चित् लघु करोतु, अहं गच्छामि। सः उक्तवान् आञ्जनेयः, मम इदानीं किमपि शक्तिः नास्ति, भवान् एव एतत् स्वीकृत्य अत्र अन्यत्र स्थापयतु, अनन्तरं भवान् गच्छतु। एतत् श्रुत्वा भीमस्य महान् कोपः, ए वानर, भवान् न जानाति अहं कः इति, इदानीं पश्यतु अहं किं करोमि, अहं वामहस्तेन भवतः पुच्छे गृह्णाति, अनन्तरम् ईदृशं गत्वा अहं दूरे भवतं एतत् करोमि, क्षिपामि, भवान् 10 किलोमीटर् दूरे पतति। भवान् मया सह ईदृशभाषणं करोति वा? अहं भीमः, अहं कुन्तीपुत्रः। अस्तु, एषः तु पुनः निद्रा मध्ये गतवान् आञ्जनेयः। एषः मनसि एव उक्तवान्, उच्चैः न उक्तवान्। एषः सामान्य वानरः, भीमः तु बलशाली अस्ति, अतः वानरस्य पुच्छस्य उन्नयनं, वानरस्य उन्नयनं कियत् बलम् आवश्यकं। सः अनायासेन वामहस्तेन अहं दूरे क्षिपामि इति तस्य मनसि चिन्तनं। सः किं कृतवान्, गृहीतवान्, पुच्छं गृहीतवान्, उन्नयनं कर्तुं प्रयत्नं कृतवान्, न शक्तवान्। अरे किं पुनः एतद् द्वयं न, पुनः पूर्णश्वासं स्वीकृत्य बहुवारं प्रयत्नं करोति, 1 इञ्च् अपि उपरि न गच्छति। एषः तु ज्येष्ठः लघु वानरः, किमपि करोति, नोदयति, कर्षयति, किमपि करोति, तत्र एक किञ्चित् दूरमपि चलनमेव न भवति, पुच्छस्य कम्पनमेव न भवति। एषः तु निद्रां करोति। तदा भीमः अवगतवान्, एषः सामान्यवानरः नास्ति, एषः कोऽपि देवः अथवा अन्य कोऽपि भवितुमर्हति, यक्षकः भवितुमर्हति, देवः भवितुमर्हति, न कोऽपि भवतु, सः सामान्यः न इति सः चिन्तितवान्। अनन्तरं सः प्रार्थनां कृतवान्, भोः क्षम्यताम्, अहं न ज्ञातवान् भवान् एकः देवः अथवा यक्षकः इति, कृपया क्षमां करोतु, कृपया मम अनुग्रहं करोतु, भवान् कः इति वदतु, मया दोषः कृतः, मम गर्वः आसीत्, अहङ्कारः आसीत्, इदानीं सर्वं गतं, भवान् कृपया वदतु भवान् कः इति पृष्टवान्। तदा सः आञ्जनेयः उक्तवान्, अहं रामभक्तः, अहम् आञ्जनेयः। अरे अहं तु आञ्जनेयभक्तः, भवतः इदानीं साक्षात्कारम् अभवत् इति मम महान् सन्तोषः। भवान् कृपया यथा अत्र त्रेतायुगे यदा भवतः स्वरूपम् आसीत् तदा इदानीं प्रदर्शयतु, अहं तद् रूपं द्रष्टुम् इच्छामि इति भीमः प्रार्थयति। यथा रामकाले आञ्जनेयस्य रूपम् आसीत्, तादृश रूपम् आञ्जनेयः धृतवान्, तस्य अनुग्रहमपि कृतवान्।
अनन्तरं सः पृष्टवान् किमर्थं भवान् अत्र एषः तु द्वारम् एतद् द्वारम् अत्र स्वर्गगमनात् अन्तः गच्छति स्वर्गं प्रति गच्छति भवान् किमर्थं तत्र गन्तुम् इच्छति इति पृष्टवान् वृत्तान्तं वदति एकं पुष्पम् आगतं द्रौपदी मम पत्नी बहु इच्छति अतः माम् उक्तवती बहूनि पुष्पाणि कृपया आनयतु इति अहम् आगतवान् सुगन्ध अनुसृत्य अत्र ईदृशम् अभवत् इति उक्तवान् अस्तु भवान् गच्छतु इति द्वारम् उद्घाटितवान् अनन्तरं भीमः अन्तः गत्वा बहूनि पुष्पाणि आनीतवान् इति कथा अग्रे गच्छति उत्तमा कथा यत्र अहङ्कारः भवति तत्र नाशनं कदाचित् एक मृगवत् भगवान् आगत्य नाशयति किञ्चित् गर्वः आसीत् भीमस्य बहु पराक्रमी मम इव बलवान् कोऽपि नास्ति इति तस्य मनसि अहङ्कारः आसीत् तस्य शमनं करणीयम् इति मत्वा अत्र आञ्जनेयः अत्र आगत्य एतत् सर्वम् अभवत् घटना अभवत् इति वयं जानीमः बहु उत्तमम् अहङ्कारः कदापि मास्तु इति अत्र कथायाः सूचना गर्वः मास्तु अस्तु पृच्छतु अद्य अहं किं पाठितवान् अद्य पुनः बन्धुवाचकशब्दानां पुनस्मरणम् अभवत् तदनन्तरं रुचिवाचकशब्दानां पाठः अभवत् अवयवानां नामानि वयं किञ्चित् ज्ञातवन्तः अनन्तरं रिक्तं पूर्णम् इति तस्य विषये किञ्चित् ज्ञानं प्राप्तवन्तः अनन्तरं षड् रसाः सन्ति षड् रसानां विषये वयं ज्ञानं प्राप्तवन्तः अनन्तरं तद् वाक्ये कथं तस्य प्रयोगः भवति इति अपि वयं ज्ञातवन्तः अनन्तरं कति कियत् द्वयोः मध्ये कीदृशभेदः अस्ति इति वयं कुत्र कति इति प्रश्नः भवति कुत्र कियत् इति प्रश्नः भवति इति अपि वयं ज्ञातवन्तः उत्तमं सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति शांति शांति।